वन्देऽहं मङ्गलात्मानं भास्वन्तं वेदविग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं कृष्णं हरिहरप्रभां जितेन्द्रियं जितात्क्रोधं सदा ध्यानपरायणाम् आनन्दनिलयं वन्दे योगानन्दं मुनीश्वरम् वेदान्तविद्यां सकलागमज्ञां दयासुधासिन्धुमनन्तरूपाम् श्रेयाज्ञवल्क्यां परिपूर्णचन्द्रां श्रीमद्गुरुं नित्यमहं नमामि। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्मा तस्मै श्री गुरवे नमः। वन्दे श्री शारदां देवीं वैष्णवादि पञ्चदेवताः गुरु च रामचन्द्रं च वासुदेवाविधानकाम् सरस्वती नमो नित्यम् भद्रकाल्यै नमो नमः। वेदा वेदांग वेदान्त विद्यास्थानेभ्य एव च सरस्वती महाभागे विद्ये कमललोचने विश्वरूपे विशालक्षी वेद्यां देहि नमोस्तुते। ॐ देव्या कवचम् ॐ नमश्चण्डिकायै मार्कण्डेयवाच ॐ यद्गुह्यं परमं लोके सर्वरक्षाकरं नृणाम् यन्न कश्चिदाख्यातां तन्मे ब्रूहि पितामह। ब्रह्मोवाच अस्ति गुह्यतमं विप्र सर्वभूतोपकारकं दैव्यासो कवचं पुण्यां तच्छृणुष्व महामुने। प्रथमं शीलपुत्री च द्वितीयं ब्रह्मचारिणी तृतीयं चन्द्रघण्टेति कूष्माण्डेति चतुर्धगां पञ्चमं स्कन्दमातेति षष्ठं कात्यायनीति च सप्तमं कालरात्रीति महागौरीति चास्तकाम् नवमं सिद्धिदात्री च नवदुर्गाः प्रकीर्तितः उक्तन्नेतानि नामानि ब्रह्मण्यैव महात्मना। अग्निना दह्यमानस्तु शत्रुमध्ये गतेरणे विषमे दुर्गमेश्चैव भयार्तः शरणं गतः न तेषां जायते किञ्चित् अशुभं रणसङ्गते नापदं तस्य पश्यामि शोकदुःखभयं नहि येस्तो भक्तः स्मृतानूनां ते समृद्धिप्रदायते। एत्वं स्मरन्ति देवेरे रक्षसे तान्न संशयः
प्रेतचञ्चातु चामुण्डा भारायी महिषासना इन्द्रिगजसमारूढा वैष्णवी गरुडासना माहेश्वरी वृषारूढा कौमारी शिखिवाहना लक्ष्मी पद्मासना देवी पद्महस्ता हरिप्रिया श्वेतरूपधरा देवी ईश्वरी वृषवाहना ब्रह्मी हंस समारूढ़ा सर्वाभरणभूषिता इत्येता मातरः सर्वः सर्वयोगा समन्वितः नानावर्णसौभाग्या नानारत्नोपशोभितः दृश्यन्ते रथमारूढा दिव्यक्रोधसमाकुलः संघं चक्रं गदां शक्तिं हलं च मुशलायुधां खेतकं तोमरं चैव परशुं पाशमेव च कुन्त्रायुधं त्रिशूलं च सर्गमायुधमुत्तमं दिव्याणं देहनाशाय भक्तानां भयाय च धारयन्त्यायुधा नित्यं देवानां च हिताय वे नमस्तेस्तु महारुद्रे महाघोर पराक्रमे महाबले महोत्साहे महाभय विनाशिनी त्राहि मां देवी दुष्पृक्षे शत्रूणां भयवर्धिनी प्राच्यं रक्षतु मामिन्द्री अग्नियामग्निदेवता दक्षिणे वटुवाराही नैऋत्यं खड्गधारिणी पदेच्छं वारुणी रक्षेत् वायव्यं मृगवाहिनी उदेच्छं पातु कौमारी ईशान्यं शूलधारिणी ऊर्ध्वं ब्रह्मणि मे रक्षेत् अधस्तद्वैष्णवी तथा एवं दश दिशो रक्षेत् चामुण्डा शशवाहना जयामेषाग्रतः पातु विजया पातु पृष्ठतः अजेता वामपार्श्वे तु दक्षिणे च पराजिता शिखामुद्योतनी रक्षेत् धूमामूर्धि व्यवस्थिता मालधारिललाटे च भुवो रक्षेत् यशस्विनी त्रिनेत्रा च भुवुर्मध्ये यमघण्टासनासिके सर्गिणी चक्षुर्मध्ये श्रोतद्वारवासिनी कपोलो कालिका रक्षेत् कर्णमूले तुषाङ्गनी नासिकायां सुगन्धा च उत्तरोष्ठे च चर्चिका अधरे चामृतकला जिह्वायां च सरस्वती दन्तान् रक्षतु कौमारी कन्धदेशे तु चण्डिका खण्डेकं चण्डघण्टा च महामाया च तालुके कामाक्षी चिबुकं रक्षेत् वाचं मे सर्वमङ्गला ग्रीवायं भद्रकाली च पृष्ठवंशे धनुर्धरे नीलग्रीवा वहिः कण्ठे नलेकं नलगौवने स्खड्गयो खड्गिनी रक्षेत् बाहो मे वज्रधारिणी हस्तयोर्दन्दिनी रक्षेत् दम्बिका चाङ्गुलेषु च नखाशूलेश्वरी रक्षेत् रक्षो रक्षे कुलेश्वरी स्तनो रक्षेत् महादेवी मणः शोकविनाशिनी हृदये ललिता देवी उदरे शूलधारिणी नाभौ च कामिनी रक्षेत् गुह्यं गुह्येश्वरी तथा पूतना कामिका मेढ्यां गूढे महिषवाहिनी कथ्यं भगवते रक्षेत् जानुनी विन्दवासिनी जङ्गे महाबला रक्षेत् सर्वकामप्रदायिनी गुल्भयो नारसिंही च पादपृष्ठे तु तेजसी पादाङ्गुलेषु रक्षेत् पादाधस्तालवासिनी नखाराद्रष्टकाली च केशं चैवोर्ध्वकेशिनी रोमकोवेषु कोवेरी त्वचं वागीश्वरी तथा
रक्तमज्जावसावासा संनिमेषांस पार्वती अंत्राणि कालरात्रि च पित्तं सा मुकुटेश्वरी पद्मावती पद्मकोशे कवे चूडामणिस्त्वधा ज्वालामुखी नखज्वाला भवेदा सर्वसंशिषो शुक्रं ब्राह्मणि मे रक्षेत् छायं सत्रेश्वरी तदा अहंकारं मनोबुद्धिं रक्षेन्मे धर्मदारिणी प्राण प्राणो तथव्याण मुडानं नं समानकां वज्रहस्त्राश्रमे रक्षेत् प्राणं कल्याणशोभना रसे रूपेश गन्धेश शब्दस्पर्शे यशयोगिनां सत्त्वं रजस्त्वमस्यैव रक्षन्नारायणी सदा आयो रक्षतु वाराही धर्मं रक्षतु वैष्णवी यशः कीर्तिं स लक्ष्मीं च धनं विद्यां च कीर्तिनी गोत्रमिन्द्राणि मे रक्षेत् पशून्मे रक्ष चण्डिके पुत्रान् लक्ष्मी महालक्ष्मीर्भार्यं रक्षतु भैरवी पण्डानं सुपदा रक्षेत् मार्गं सेमकरी तदा राजद्वारे महालक्ष्मीर्विजयः सर्वदा स्थितः रक्षाहीनं तु यस्थानं वर्जितं कवचेन तो तत्सर्वं रक्ष मे देवी जयन्ती पापनाशिनी पदमेकं न गच्छेतु यदिच्छेच्छोभनात्मनः कवचेन वृतो नित्यं यत्र यत्रैव गच्छति तत्र तत्रार्थलाभश्च विजयः सर्वकाम्यिकः यं यं चिन्तयते कामं तं तं प्राप्नोति निश्चितं परमेश्वर्यमतुलं प्राप्यते भूतले पुमान् निर्भयो जायते मर्त्य संगमेष्वपराजितः त्रैलोक्येतो भवेत् पूज्यः कवचेनावृतः पुमान् इदं तु देव्या कवचं देव्याणामपि दुर्लभम् यः पठेत् तदयो नित्यं त्रिसन्ध्या श्रद्धवान्वितः देवी कला भवेत् तस्य त्रैलोक्यस्य पराजितः जीवद्वर्षशते साग्राम् अपामित्तोऽपि वर्जितः नश्यन्ति व्याधयः सर्वे वृथा विस्फोटकादयः स्थावरं जङ्गमं चैव कृत्रिमं चापि यद्विषाम् अवेचाराणि सर्वाणि मन्त्रयन्त्राणि भूतले भूषराख्येशलस्यैव जलदाश्चोपदेशिकः सहजाकुलजामाला डाकिनी शाकिनी तथा अन्तरिक्षस्य घोराच डाकिनीश्च महाबलः ग्रहभूतपिशाचश्च यक्षगन्धर्वरक्षसः ब्रह्मा रक्षस वेतालः कुष्मण्डा वैरवादयः नश्यन्ते दर्शनातस्य कवसे हृदि संस्थिते मनोन्नतिरवेदज्ञ शेषो वृद्धेकरम्बराम् यशसा वर्तते सोऽपि कीर्तिमन्देत भूतले जपेत् सप्तशती चण्डी कृत्वा तु कवचं पुरा यावद्भूमण्डलं धत्ते शैले काननकाननाम् तावतिष्ठति मेदिन्यां संसदि पुत्रपौत्रकी देहान्ते परमं स्थानं यत्सुरेऽपि दुर्लभम् प्राप्नोति पुरुषं नित्यं महामाया प्रसादतः लभते परमं रूपं शिवेन सह मोदते इति देव्यागमसं सम्पूर्णम्। ओम अठ अर्गला स्तोत्रम्। ओम नमः चण्डिकायै। मार्कण्डे उवाच ओम जयन्ते मंगला काली भद्रकाली कपालिनी दुर्गा क्षमा शिवा धात्री स्वाहा स्वधा नमोस्तुते। जयत्वं देवी चामुण्डेर् जय भूतरतिहारिणी जय सर्वगते देवी कालरात्रे नमोस्तुते।
मधुकैटविभ्रान्ति विधात्रे वरदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। महिषासुरनाशी भक्तानां सुखदे नमः। रूपं देहि जयं देहि यशो देहि दिशो जहि। रक्तबीजे वडे देवी चण्डमुण्डविनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। शुम्भस्यैव निशुम्भस्य त्वं रक्ष च समर्दिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। वन्दिताङ्घ्रियुगे देवी सर्वसौभाग्यदायिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। अचिन्त्यरूपचरिते सर्वशत्रो विनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। नतेभ्यः सर्वदा भक्त चण्डिके दुरितापहे। रूपं देहि जयं देहि यशो देहि दिशो जहि। स्तुवद्भ्यो भक्तिपूर्वकं चण्डिके व्याधिनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। चण्डिके सततं यज्ञं मर्शयन्त्याहि भक्तितः। रूपं देहि जयं देहि यशो देहि दिशो जहि। देहि शुभकरां रोग्यां देहि मे परमं सुखं। रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि दिशतं नाशं विदेहि बलमुच्चकैः। रूपं देहि जयं देहि यशो देहि दिशो जहि। विदेहि देवि कल्याणं विदेहि परमं श्रियं। रूपं देहि जयं देहि यशो देहि दिशो जहि। शूरासुरशिरोरत्न निघ्नुष्टसारम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। विद्यावन्तं यशस्वन्तं लक्ष्मीवन्तं जनं कुरु। रूपं देहि जयं देहि यशो देहि दिशो जहि। प्रसन्नदरिद्रदर्पग्ने चण्डिके प्रणदाय मे। रूपं देहि जयं देहि यशो देहि दिशो जहि। चतुर्भुजे चतुर्वक्त्रं संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दिशो जहि। कृष्णेन संस्तुते देवी स्वस्य भक्ता सदाम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। हिमाचलसुतानाथ संस्तुते परमेश्वरी। रूपं देहि जयं देहि यशो देहि दिशो जहि। इंद्रियाणि प्रतिशद्भाव ऊजिरे परमेश्वरी। रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी प्रसन्नदित्यदर्प विनाशिनी। रूपं देहि जयं देहि यशो देहि दिशो जहि। देवी भक्तजनोद्दाम दत्तानन्दो नदम्बिके। रूपं देहि जयं देहि यशो देहि दिशो जहि। पत्नीं मनोरमां देवी मनोभित्तानुसारिणीं। तारिणीं दुर्गसंसार सागरस्य कुलोद्भवाम्। इदं स्तोत्रं पठित्वा तो महास्तोत्रं वदन्नरः सतो सप्तशती संख्या वरमाप्नोति शाम्बदाम्। इति देव्यार्गलास्तोत्रं सम्पूर्णम्। ॐ अथ ध्यानम्। खड्गं चक्रगदेषु शापपरिघा चोलं वृषन्दिं शिरः। सङ्घां सङ्गदधिं करे स्त्रीनयनां सर्वाङ्गभूषावृतां। नीलास्मद्दुतिमस्य पाशदशकां सेवे महाकालिकां। यामास्तोत्सविते हरो कमलजो
हन्तों मधुं केतभाम् अस्राक्षक्परशृङ्गदेशकुलिशाम् परमां धनुष्कुण्डिकाम् दन्दां शक्तिमशिं च शरमजलजाम् खण्डां सुराभाजनाम् शूलां पाशसुदर्शने सदधतीम् हस्ते प्रसन्नार्णनाम् सेवे शैर्यसमर्दिनीमिह महा लक्ष्मीं सरोजस्थिताम् खन्ताशूलहलानि शङ्खमुचले सगरं धनुस्सायकाम् हस्ताब्जैर्दधतीं घणन्तविलसात् सीतां सुतुल्यप्रभाम् गौरी देहसमुद्भवं त्रिजगतां मादारभूतं महा पूर्वामत्र सरस्वतीमनुभजे सम्भादिदेत्यार्दिनी। ॐ क्लीं ऋषिरुवाच पुराशुभ्यान् सम्भव्य मसूराभ्यं शशीपते त्रैलोक्यं यज्ञभागस्य हरितमदलवाश्रयात् तावेव सूर्यतं तद्वात् अधिकारं दधेन्दवाम् कोरेरमदयं यम्य चचाक्रे वरुणश्च च तामेव पनवर्धिश्च शक्रतुर्वह्निकर्म च ततो देवा विनिर्धृता भ्रष्टराज्यः पराजितः हिताधिकारस्थितस्ता ताभ्यं सर्वे निराकृतः महासुराभ्यं तं देवीं संस्मरन्त्या पराजिताम् तयास्माकं वरो दत्तो यथोपं सुस्मिताखिलः भवतं नाशयिष्यामि तत्क्षण परमात्मदा इति कृत्वा मतं देवा हिमवन्तं नगेश्वराम् जग्मुस्त्रय ततो देवीं विष्णुमायां ततस्तुवुः देव्या ऊचुः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृतिभद्रायै नियता प्रणता स्मराम रुद्रायै नमो नित्यायै गौरीधात्रे नमो नमः ज्योत्स्नायै चण्डरूपिण्यै सुखायै सततं नमः कल्याणे प्रणितां वृद्ध्यै सिद्ध्यै कुर्मो नमो नमः नैऋत्यै भूर्भतं लक्ष्मी सारवण्यै ते नमो नमः दुर्गायै दुर्गपारायै सारायै सर्वकारिणे ख्यात्यै तदेव कृष्णायै धूम्रायै सततं नमः अते सौम्याति रुद्रायै नतस्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै दिव्यै कृष्णै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्यविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु
शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः। इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्मै व्याप्ति दिव्यै नमो नमः। चितिरूपेण यत्कृष्णे मेतद्व्याप्तस्थितं जगत् नमस्तस्यै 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 नमो नमः। सा सूर्यपूर्वमविष्ट संशया तथा सुरेन्द्रेण दिनेश सेविना करोतु साना सुवहे सुवेश्वरी शुभानि भद्राण्यपि हन्तु शापदाम्। या संस्प्रतं शुद्धतयत्यतापिटै रसमाभिरीशा च सुरेन्द्रमस्यते। या संस्मृता तत्क्षणमेव हन्ति नः सर्वापदो भक्ति विनम्रमूर्तिभिः। हरिशिरोवाच एवं स्तदा युक्तानां देवानां तत्र पार्वती स्नातोमभ्याययोतो ये जाह्नव्या पुननन्दनः। साब्रवीट्टन् सुरान् शुभ्रान् भवद्भिस्तूयते त्रकाम् शरीरकोशदस्याया समुद्भूता प्रविश्चिवा स्तोत्रं समेतत क्रियते शुम्भादित्या निराकृते। देव्यै समेते समरे निशुम्भे नापराजिते। शरीरकोशयत्तस्य पार्वत्या निःसृताम्बिका कोशिकेतो समस्तेषु ततो लोकेषु गीयते। तस्यामि निर्गतायन्तो कृष्णा भुंसापि पार्वती कालीकेतो समाख्याता हिमाचलाकिडाश्रया। दतोऽम्रीकम्बरं रूपां बिभ्राणं सुमनोहरां ददर्च चण्डमुण्डश्च भृत्यो शुम्भानिशुम्भयोः ताभ्यं सुशब्दाय चख्याता
अतीव सुमनोहरा कप्यस्ते से श्री महाराज भासयन्ति हिमाचलाम् नेवातादृक् भद्रूपाम् दृष्टं केनचिदुत्तमाम् ज्ञायतां कप्यसो देवी गुह्यातं चासुरेश्वरा स्त्रीरत्नामति चार्जज्ञे देतायन्ति दिशस्तिशा सातो तिष्ठन्ति दैत्येन्द्रा तां भवान् द्रष्टुमर्हति यानि रत्नानि अन्नो जगत्सन्नानि वे प्रभो त्रैलोक्ये तो सहस्राणि साम्प्रतं भ्रातिरे गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातातरुश्चायां तथैवोश्चोस्रवाह्ययः विमानं हंस संयुक्ता नेतस्तिष्ठन्ति रङ्गिणे रत्नभूतामिहानीतां यदा चिद्देवसोद्धृतां निधीरेतो महापद्मा समानीतो धनेश्वरात् किञ्च क्लिग्निर्दोषाम्भे मालामं मालपङ्कजां छत्रं ते वारुणं गेहे काञ्चरत्नानि वेष्टिष्टे तथायं यच्च नरो पुराचीनस्रवप्रयो मृत्योत्तकालिज्ञानाम शक्तेरेषा तया हृदाम् आशा सलीलराजस्य भ्रातुस्तवत्वरिगृहे निशुम्भश्चाम्बिकास्तश्च समस्ता रत्नजातयः वह्निरपेटधोतुम्या मग्निचेशवाससि एवं दैत्यैर्रत्नानि समस्तान्याहृतानि ते स्त्रीरत्नमेष कल्याणि त्वया कस्मान्न न गृहे ऋषिरोवाच निशम्येति वसस्सुम्भ सदा चण्डमुन्दयोः प्रेषयामास सुग्रीवां धृतं दिव्या महासुराम् इति चेति च वक्तव्या सा गत्वा वचमां मया यदा तप्येति संमित्या तथा कार्यं तया लघु सोलद्देशोतिशोभये सा देवी तं तथा प्राह श्वक्ष्मलं मकुलगिर्या दूतोवाच देवी दैत्येश्वरे शुम्भो त्रैलोक्ये परमेश्वर दूतोऽहं प्रेषितस्तेन वत्स्वाग्रहिमागतः अव्याहतज्ञ सर्वासो यः सदा देवयोनिशो निर्जेताखिल दैत्यानि स यदाह शृणुष्व तथा मम त्रैलोक्यमखिलां मम देवावशानुगः यज्ञभागानहं सर्वान् मन्वस्यामि पृथक् पृथक् त्रैलोक्ये वररत्नानि ममावश्यन्यशेषतः तथैव गजरत्नं च हित्वा देवेन्द्रवाहनां क्षीरोदामादनोद्बोधां मस्वरत्नं ममामरे उच्चे श्रवण संज्ञा तत्त्वज्ञः समन्विते यानि चन्यानि देवेषु गन्धर्वेषु रगेषु च रत्नभूतानि भूतानि तानि मन्येन शोभने स्ते रत्नभूतं तं देवी लोके मन्यामहे वयम् सात्वं मत्मानुभागच्छ यत्रो रत्नभुजो वयम् मम जाम्बापि निशुम्भपुरविक्रमां भजतं पञ्चलापाङ्गी रत्नभूता शिवे यतः परमेश्वर्यमतुलां प्राप्यसे भक्तग्रहात् एतद्बुद्ध्या समालोक्य मत्परिग्रहता व्रजा ऋषिरोवाच इत्युक्त्वा सा तथा देवी गम्भीरान्तस्मिता जगौ दुर्गा भवति भद्रा एदं धार्यते जगात् देव्योवाच सत्यायुक्तं दयानाद मिथ्या किं चित्तयोदिताम् त्रैलोक्याधिपते शुम्भो निशुम्भश्चाति तादृशः किं तत्त्वप्रयज्ञायां मिथ्या तत्क्रियते कथाम्
श्रूयादान् परमाश्रुद्नि मतिज्ञानकृतं पुरा यो मां जयति संग्रामे यो मे नरकं व्यपोहति यो मे प्रतेवलो लोके समे वर्ता भविष्यति तदा गच्छतु शुम्भोऽत्र निशुम्भो महासुरः मां जित्वा किं सरेणात्र प्राणिं गृह्णातु मे लघु दूतोवाच अवलिप्तासि मे त्वं देवि ब्रूहि समागतः त्रैलोक्येषु पुनः तिष्ठे दगरे शुम्भानिशुम्भयोः अन्ये चामपि दैत्यानां सर्वे देवा नरवे युधि तिष्ठन्ते सन्मुखे देवे किं पुनस्ते तमेकिका सज्जया सकला देवान् तस्थो येषां न योग्यगुहे शुम्भादीनं कथं तेषां त्रियासात्मा समसुखां सात्वं गच्छासमे वोक्तां पार्श्वं शुम्भानिशुम्भयोः केशाकर्षान् विक्रोक्तो प्रवां मां न करिष्यति देव्यौ वाच एवमेतद्बले शुम्भो निशुम्भश्चातिवीर्यवान् किं करोमि प्रतिज्ञामे यदा न लोचिता पुनः स्वात्वं गच्छामयो द्वक्त्वा ते यदेतं तत्प्रदकृतः तदा साक्षात् सरेन्द्राय समायुक्तं करोतु ताम्। इति श्री मार्कण्डेय पुराणे सावर्णिकमन्वन्तरे देवी माहात्म्यम्। ॐ ऋषिरुवाच देव्या हते तत्र महासुरेन्द्रे सेन्द्रासुरावह्निपुरोगमस्ताम् कात्यायनी तुस्तु वरस्थलाभात् विकासवक्रन्यविकासितासनः देवे प्रपन्नार्ति हरे प्रसीद प्रसीद मातर्जगतोऽखिलस्य प्रसीद विश्वेश्वरि पाहि विश्वम् त्वमीश्वरी देवी सरासरस्य आधारभूता जगतस्त्वमेका महीस्वरूपेण यतस्थितासि अपां स्वरूपस्थितया त्वयेतत् व्यात्यायते कृत्यमनड्डवीर्ये दम्भेष्णवे शक्तिनमन्तवीर्या विश्वस्य बीजं परमासि माया सम्मोहितं देव समस्तमेतत् त्वं मे प्रसन्ना भुवि मुक्तिहेतु विद्या समस्तास्तव देवि भेदा श्रियः समस्तात् सकलात् जगत्सु त्वयैकया पुरितत्तमेतत् काते स्तुतिस्तभ्यपरा परोक्तिः सर्वभूता यदा देवे सर्वमुक्तिप्रदायिनी स्तं स्तुतास्तु एका वा भवन्तु परमोक्तयः सर्वस्य बुद्धिरूपेण जनस्य हृदि संस्थिते स्वर्गापवर्गते देवी नारायणि नमोऽस्तुते कालाकास्तादिरूपेण परिणामप्रदायिनी विश्वस्य परतो शक्ते नारायणि नमोऽस्तुते सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्धसाधिके शरण्ये त्र्यम्बके गौरी नारायणि नमोऽस्तुते सृष्टिस्थितिविनाशानां शक्तिभूते सनातनी गुणाश्रये गुणमयी नारायणि नमोऽस्तुते शरणागतदीनार्ता परित्राणपरायणे सर्वस्यार्तिहरे देवी नारायणि नमोऽस्तुते हंसयुक्ता विमानस्ते ब्रह्मणि रूपधारिणी कोशभ्य शरीरे देवी नारायणि नमोऽस्तुते त्रिशूलचन्द्रहिधरे महावृषभवाहिनी
माहेश्वरेश्वरूपेण नारायणि नमोऽस्तुते। मयूरकुक्कुटे वृत्ते महाशक्तिधरे नघे कौमारे रूपसंस्थाने नारायणि नमोऽस्तुते। शङ्खचक्र गदाशङ्ख गृहीता परमायुधे प्रसीद वैष्णवी रूपे नारायणि नमोऽस्तुते। गृहीतोग्र महाचक्रे द्रष्टोदित्य वसुन्धरे वराहरूपिणीषि नारायणि नमोऽस्तुते। नृसिंहरूपनोग्रेण हन्तुं दैत्यानकोद्यमे त्रैलोक्यत्राणि सहिते नारायणि नमोऽस्तुते। किरीटिना महावज्रे सहस्राननोज्ज्वले वृत्न प्राणहरे चन्द्रे नारायणि नमोऽस्तुते। शिवदूतिस्वरूपेण हतादित्य महाबले घोररूपे महारावे नारायणि नमोऽस्तुते। द्रष्टाकरालवदने शिरोमाला विभूषणे चामुण्डे मुण्डमथने नारायणि नमोऽस्तुते। लक्ष्मी लज्जे महाविद्ये श्रद्धे पुष्टे स्वदे ध्रुवे महारात्रे महाविद्ये नारायणि नमोऽस्तुते। मेधे सरस्वती वरे भूते भ्रामरिषामसि नियते त्वं प्रसीदेसि नारायणि नमोऽस्तुते। सर्वस्य रूपे सर्वेशे सर्वशक्ति समन्विते भयेभ्यस्त्राहि नो देवी दुर्गे देवी नमोऽस्तुते। एतत्ते वरनं सौम्यां लोचनत्रयभूषितां पातु नः सर्वभीतिभ्यः कात्यायनि नमोऽस्तुते। ज्वाराकरालमुत्तुक्ते मशोणासुरसुन्दरां त्रिशूलं पातु नो भद्रकाली नमोऽस्तुते। येनस्ते दैत्यतेजासि स्वनेन पूर्यतां जगात् सा घण्टा पातु नो देवी पापेभ्यो नासुरानिव। असुरासुग्रवापङ्क छातिश्चेजकरोज्ज्वलः शुम्भाय खड्गो भवतु चण्डिके तं तनाभयाम्। रोगान् शेषानपहं तुरुस्त्वा रोस्तातु कामान् सकलान् वेस्तान् तामाश्रितानां न विवन्दनाम् तामाश्रितां व्याश्रयतां प्रयन्ते। एतत्कृतायात् कदनां त्वयाद्य धर्मादिशं देवी महासुराणां रूपैरनेकैर्बहुतात्ममूर्ति कृत्वाम्बिकेतात् प्रकरोति कन्या। वेद्यासु शास्त्रेषु विपन्नदेपे व्याद्येषु वाक्येषु सकात्वदन्या। मामाटकर्तेति महान् दधाकरे विव्रामयत्ते त्वरितत्वविश्वाम्। रक्षां चियत रोगविशास्वनागा यतरारयोधास्सु बलानि यत्र दावालयो यत्र दधामि मध्ये यत्र स्थितात्मां परिपासि विश्वाम्। विश्वेश्वरेत्मां परिपासि विश्वाम्। विश्वात्मिका नारयसीति विश्वाम्। विश्वेशवन्द्या भवति भवन्ति विश्वाश्रयाये त्वमि भक्ति नम्रा। देवे प्रसेन परिपालनोटिमिते नित्यां यथा सूरध्वनेषु सद्या।
पापानि सर्व जगताम् असंयन्तो उत्पन्नकाचान्यता महतोपसर्गा प्राणादं प्रसितं ते देवी सर्वतिहारिणी त्रैलोक्यवाणिनि विद्ये लोकानां वरदा भव। देव्योवाच वरदां सुरगणा वरं यन्नेन स्थिता तं पुनश्चं प्रयच्छामि जगातामुपकारणम्। देवा ऊचुः सर्वबाधप्रशमनं त्रैलोक्यस्य अखिलेश्वरी एवमेव तया कार्यम् अस्मद्वैरे विनाशनम्। देव्योवाच वैवस्वतन्त्रे प्राप्ते अष्टाविंशतितमे युगे शुम्भनिशुम्भसंसिद्ध ममुत्सत्ते महासुरो नन्दगोपगृहे जातां यशोदा गर्भसम्भवा ततस्तो नाशयिष्यामि विन्ध्याचलनिवासिनीं पुनरप्यापीठे द्रोणे रूपेण पृथिवीतले अवतीर्णा हनिष्यामि देवातिष्ठन्तु दानवाः भक्षयन्तश्चाग्रूणां वेद्याचिन्तं महासुरान् रत्नादन्ता भविष्यन्ति दाण्डीमीकुशरोपमः ततो मां देवतां स्वर्गे मर्त्यलोके च मानवः स्तुवन्तो व्याहनिष्यन्ते सततं रत्नदन्तिकाम् भूयस्य चातवार्षिक्या मणावृष्टा ममद्भसे मुनिभिः संस्तुता भूमो सम्भाविष्यामयो निजा तथा सतेन नेत्राणां निरीक्षामि अनन्मुनि कीर्तयस्यन्ति मनुजा शताक्षी मेति मातदः ततो मामखिलं लोकामात्मा समुद्भवे हरिष्यामि सुरालोके राकृष्टे प्राणिनासुरै शाकम्भरति विख्याति तदा यस्यामहं भुवे तत्रैव स विदिष्यामि दुर्गामाख्यं महासुरां दुर्गादेवीति विख्यातां तन्मे नाम भवेष्वति पुनस्याहं यदां भीमां रूपं कृत्वा हिमाचले रक्षांसे भक्षयिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयः सर्वे स्तुष्यन्त्यन्नमूर्तयः भीमादेवीति विख्यातां तन्मे नाम भवेष्वति यदा रोनक्षत्रैलोक्ये महाबाधं करिष्यति तदाहं भ्रातरं रूपां कृत्वा मग्गे समुद्रदाम् त्रैलोक्यस्यैटार्जाय वादिष्यन्ते महासुरान् भ्रामर्तिसिमाख्यात्वां तदा शुम्भस्य सर्वतः यत्तेनं यदा यदा बाधा दाना बुद्धा भविष्यति तदा तदा वदीर्याहं करिष्याम्यहं संशयः। इति श्रीमार्कण्डेयपुराणे सावर्णिकमन्वन्तरे देवी माहात्म्यम् अतः तन्त्रोक्तदेवी सूक्तम्। ॐ नमो देव्ये महादेव्ये शिवाय सततं नमः। नमः प्रकृते भद्राये नियता प्रददास्मदां रुद्राय नमो नित्याये गौरे धात्रे नमो नमः। ज्योत्स्नाय चन्द्ररूपिण्ये शोकाय सततं नमः। कल्याणे प्रणीतं वृद्धे सिद्धे कुर्मो नमो नमः। नैऋत्ये पूर्वतां लक्ष्मी सारवण्ये ते नमो नमः। दुर्गाय दुर्गपाराय साराय सर्वकारिणे ख्यात्यै तथैव कृष्णाय धूम्राय सततं नमः। अदे सौम्यादिरुद्राय नतस्तस्यै नमो नमः। नमो जगत्प्रतिष्ठाय दिव्ये कृष्णे नमो नमः।
या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेतनित्यविधीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु श्रद्धारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु स्मृतिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु सततं तस्मै व्याप्ति दिव्ये नमो नमः चितिरूपेण या कृष्णा मे तद्व्याप्तस्थितं जगत् नमस्तस्यै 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 नमो नमः इति श्रीदेव्यां सम्पूर्णा ॐ सन्नो मित्रः संवरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः
शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायुः त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्माम् अवतु तद्भक्तारम् अवतु अवतु माम् अवतु भक्तारम्। ॐ शान्ति शान्ति शान्तिः। এতিয়াৰে পৰা প্ৰথম খবৰ 24/7 উপলব্ধ টাটা প্লে 1981, এয়াৰটেল ডিজিটেল টিভি 636, জিঅ' টিভি 1011, GTPL 273, JCC 370, NXT ডিজিটেল 135, NXT ডিজিটেল মহাভৈৰৱ 139, DCN 161, নুমলীগড় ৰিফাইনাৰী 06, ত্ৰিবেণী 161।